श्रीबडगुभैरवष्टोत्तरशतनामस्तोत्रम्। ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठा तनोकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिषि च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरी हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तं भीमारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतीविः अष्टोत्तरशतं नाम्ना भैरवस्य महत्। ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठा तनोकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिषि च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरी हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तं भीमारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतीविः अष्टोत्तरशतं नाम्ना भैरवस्य महत्। ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठा तनोकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिषि च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरी हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तं भीमारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतीविः अष्टोत्तरशतं नाम्ना भैरवस्य महत्।
ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठातनो कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तम्भी मारणाक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधिकान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतीविः अष्टोत्तरशतं नाम्ना भैरवस्य महत् ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठातनो कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तम्भी मारणाक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधिकान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतीविः अष्टोत्तरशतं नाम्ना भैरवस्य महत् ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठातनो कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तम्भी मारणाक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधिकान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतीविः अष्टोत्तरशतं नाम्ना भैरवस्य महत्
ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपपानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठा तनु कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतभो योगिनी पतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बर सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्कर प्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तम्भी मारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतिविः अष्टोत्तरशतं नाम्ना भैरवस्य महात् ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपपानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठा तनु कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतभो योगिनी पतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बर सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्कर प्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तम्भी मारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतिविः अष्टोत्तरशतं नाम्ना भैरवस्य महात् ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपपानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठा तनु कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतभो योगिनी पतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बर सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्कर प्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षका भूधरो भूधरादिषु भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तम्भी मारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुतिविः अष्टोत्तरशतं नाम्ना भैरवस्य महात्
ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठातनो कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनी पतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षकः भूधरो भूधराधीशो भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तं भीमारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुर्देवः अष्टोत्तरशतं नाम्ना भैरवस्य महत् ॐ ह्रीं भैरवभूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रक्तपानपः सिद्धसिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठातनो कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनी पतिः धनदो-धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालकपालमाली च कमनीयः कलानिधि त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः वटको बहुवेशस्य खट्वाङ्गवरधारकः भूताध्यक्ष पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरे हरिणा पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धव अष्टमूर्तिनिधीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः चिकीर्षकः भूधरो भूधराधीशो भूपतिर्भूधरात्मज कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बणो मोहनस्तं भीमारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बालिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टपूतनिसेवितः कामी कलानिधि कान्त कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्य प्रभु विष्णुर्देवः अष्टोत्तरशतं नाम्ना भैरवस्य महत्